चतुष्षष्ट्या तन्त्रै सकलमभिसन्धाय भुवनं स्थितस्तत्तत्सिद्धे प्रसवपरतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरथरवीशितकिरणः स्मरोऽहं सहसक्रः तदनु च परामारहरयः अमीरुल्लेखाभिः त्रिशुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवतम् स्मरं योनिं लक्ष्मीं त्रेतायमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ते त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्यन्तः सुरभिः घृतधाराहुतिशतैः शरीरत्वं शम्भ शशिमिर अक्षरोहायुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषि त्ययमु भयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः मनस्त्वं यो मत्त्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमि त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनमभिषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीम् अविशिव समानव्यवसितं ययोकान्त्यायान्त्या शशिकिरण सारूप्यशरणेः विधूतान्तार्धान्ता विलसति च कोरीव जगति समुन्मीलात्सम्मेत् कमला मकरन्दैकरसिकं भजेऽहं साद्वन्द्वं किमपि महतं मानसचरं यदालापादाष्टा तसगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमध्यापय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतिं तां च समयं यदा लोके लोकन् दहति महती क्रोधकलिते तयाग्रा या दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं सत्या तिमिरपरिपन्थे स्फुरणया स्फुरन्नारत्ना भरणपरिणन्धेन्द्रधनुषं
तव श्यामं मेघं कामपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्